इत्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिम् यो नित्यमच्युतपदाम्बुजयुग्मरुक्मं व्यामोहतस्तडितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये। नमो नमो यामुनाय यामुनाय नमो नमः। नमो नमो यामुनाय यामुनाय नमो नमः। यत्पदाम्भोरुहध्यानविध्वस्ता शेषकल्मषा वस्तुतामुपयातोऽहं यामुनेयन्नमामि तं स्वधर्मज्ञानवैराग्यसाध्यभक्तेकगोचरः नारायणः परं ब्रह्म गीताशास्त्रे समीरितः ज्ञानकर्मात्मिके निष्ठे योगलक्ष्ये सुसंस्कृते आत्मानुभूतिसिद्ध्यर्थे पूर्वषट्केन चोदिते मध्यमे भगवत्तत्त्वयाथात्म्यावाप्तिसिद्धये ज्ञानकर्माभिनिर्वर्त्यो भक्तियोगः प्रकीर्तितः प्रधानपुरुषव्यक्तसर्वेश्वरविवेचनम् कर्मभिः भक्ति इत्यादि पूर्वशेषोऽन्तिमोदितः अस्थानस्नेहकारुण्यधर्माधर्मधिया कुलं पार्थं प्रपन्नमुद्दिश्य शास्त्रावतरणं कृतम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। यतिपरिबृढो यद्गीतानाम् अदर्शयदञ्जसा निगमपरिषन्नेदीयां सन्निरामयमाशयम् जननपदवीयातायातश्रमापहरान् धियं जनयतु समेदेव श्रीमान् धनञ्जयसारथिः। अनुचितपदवीभिश्चिन्तयित्वा प्रयातान्यलमलमतिमात्रत्रासचिन्ताविषादैः उपनिषदमुदारामुद्वमन् पाण्डवार्थं शरणमुपगतानां त्रायते बंद करो शार्ङ्गधन्वा इनपक्म यत्पदाम्भोरुहध्यानविध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहम् आचेर्य। ॐ श्रियः पतिः निखिलहेयप्रत्यनीककल्याणैकतानः श्वेतरसमस्तवस्तुविलक्षणानन्तज्ञानानन्दैकस्वरूपः स्वाभाविकानवधिगातियज्ञानबलैश्वर्यवीर्यशक्तितेजः प्रभृत्यसङ्ख्येय कल्याणगुणगणमहोदधिः स्वाभिमतानुरूपैकरूपाचिन्त्य दिव्याद्भुतनित्यनिरवध्यनिरतिशयौ उज्ज्वल्यसौन्दर्यसौगन्ध्यसौकुमार्यलावण्ययौवनाद्यनन्तगुणनिधिदिव्यरूपः स्वोजितविविधविचित्रानन्ताश्चर्यनित्यनिरवध्या परिमितदिव्यभूषणः स्वानुरूपासङ्ख्येया चिन्त्यशक्तिनित्यनिरवध्यनिरधियकल्याणदिव्यायुधः स्वाभिमतानुरूप नित्यनिरवध्यस्वरूपरूपगुणविभवैश्वर्यशीलाद्यनवधिकातिशयासङ्ख्येय कल्याणगुणगणश्रीवल्लभः। एतावत्पर्यन्तमभूत् अग्रिमं द्रष्टव्यम्। स्वसङ्कल्पानुविधाय स्वरूपस्थितिप्रवृत्तिभेदाशेषशेषतैकरतिरूपनित्यनिरवध्यनिर्दिशयज्ञानक्रियैश्वर्याद्यनन्त गुणगण अपरिमितसूरिभिः अनवरताभिष्टुतचरणयुगलः वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः। अतः नित्यनिरवध्यनिरतिशयज्ञानक्रिया एतावत्पर्यन्तम् आलोकितम्। ज्ञानक्रियैश्वर्याद्यनन्तगुणगण अपरिमितसूरिभिः अनवरत अभिष्टुतचरणयुगलः इत्यासीत्। तत्र स्वसङ्कल्पानुविधायी तत्पठन्ति वा? अथ नित्यपरिजनविशिष्टतां दर्शयति स्वसङ्कल्पेति।
स्वरूपं धर्म्यंशः अवस्थानम्। श्रीमते रामानुजाय नमः। अशेषशेषतैकरतिरूप नित्य निरवध्य अनंत गुणगणाः अपरिमित गुणगणाः ये परं दिव्यसूरयः तैः अनवरत अभिष्टुत चरणयुगलः। नित्यज्ञानक्रियाः इमे एतेषां ज्ञानं कदापि संकुचितमेव न भवति। वयं बद्धाः अस्माकं ज्ञानं मध्ये मध्ये वारं वारं संकुचितं भवति। रजोगुण आविर्भावे तमोगुण आविर्भावे अस्माकं ज्ञानं संकुचितं भवति। वदामः खलु इदानीं मास्तु ज्ञानं किमपि न चलति इति, बुद्धिः न चलति इति शब्दप्रयोगं कुर्मः। नाम अस्मत्कृते यदा मूड् भवति तदानीमेव ज्ञाने विस्तारः दृश्यते इव भाति। यतोहि वयं बद्धाः। ये परं नित्याः दिव्यसूरयः ते नित्यज्ञानक्रियाः। ज्ञानमपि कदापि संकुचितं न भवति, क्रियापि कदापि ध्वस्ता न भवति। अनवरतं परमपुरुषक्रियायां कैङ्कर्ये एव भवन्ति। तत् कैङ्कर्यभावात् विरतिः एव न भवति। विरतिं न कामयन्ते। किमपि किमपि परमपुरुषस्य सेवादिकं कुर्वन्त एव भवन्ति। नित्यज्ञानाः नित्यक्रियाः नित्यज्ञानं नित्यक्रियावत्वं तदेव ऐश्वर्यं तेषाम्। अतः स्पष्टयन्ति ते च सर्वे नित्याः। तेषां स्वरूपं स्वभावः सर्वोऽपि नित्यः। अतः अशेषशेषतैकरतिरूपाः नित्यम् अशेषशेषतैकरतिरूपाः निःशेषेण शेषतां रसयन्ते, नाम अनुभवन्ति। शेषत्व अनुभवे नित्यरूपेण नैरन्तर्येण भवन्ति। अतः स्वरूपनित्यत्वस्य सर्वात्मसाधारणत्वात् मुक्तवत् कदाचिदाविर्भूतस्वरूपत्वम् इह नित्यशब्देन व्युदस्यते। मुक्तः यदा मुक्तो भवति तदानीं तदीयं स्वरूपम् आविर्भूतं भवति। तावत्पर्यन्तं संकुचितमेव, यतोहि बद्धावस्थायां भवति। परन्तु नित्यानां कदापि संकोचः न भवत्येव। अतः मुक्तान् निरस्य नित्यान् प्रतिपादयितुमेव नित्यनिरवध्य सर्वदा एव एते नित्यरूपेणैव ज्ञानक्रियैश्वर्याः इत्येवं रूपेण उपपादयति। अतः तं स्पष्टयति नित्यासङ्कुचितज्ञानादिगुणाः इत्यर्थः। तत एव निरवध्याः। अवध्यन्नास्ति, तत एव इत्यत् नित्यज्ञानक्रियाः, अतः अवध्यमपि नास्ति। सर्वदा ये प्रकाशज्ञानाः सर्वदा ये जागृताः भवन्ति तेषां कृते सर्वदा अवध्यं दुःखमेव न भवति। येषां जागृतिः अपगच्छति तेषां कृते एव दुःखम् अवध्यं। सर्वदा जागृताः सर्वदा दुःखरहिताः अवध्यरहिताः निर्गतम् अवध्यं येषां ते निरवध्याः।
अतः स्पष्टयन्ति नित्यज्ञानादिगुणाः अत एव हेतोः निरवध्याः अवध्यरहिताः प्रतिबन्धकरहिताः दोषरहिताः कोऽपि क्लेशः न भवति क्लेशकर्मादि क्लेशकर्म स्वातन्त्र्य अभिमानादि दोषादिरहिताः क्लेशः कः अवध्यं किं चेत् तत् स्पष्टयति क्लेशः कर्मसम्बन्धः स्वातन्त्र्य अभिमानं तदेव अवध्यं दोषः तादृशदोषादिरहिताः येषां नित्यम् असङ्कुचितज्ञानं तेषां कृते अहङ्कारस्य प्रसक्तिरेव नास्ति नित्यं ज्ञानं नित्यं क्रिया कैङ्कर्य अभावे एव अस्माकं बुद्धिः अन्यत्र स्वातन्त्र्येण अहंभावेन चिन्तनं प्रवर्तयति यः सर्वदा कैङ्कर्यरतः तत्कृते अन्यत्र बुद्धिरेव न गच्छति अतः क्लेशः अल्पो भवति कर्मसम्बन्धः न भवति कर्मसम्बन्धाभावादेव नित्यकैङ्कर्यम् अतः अभिमानादिदोषः अपि न भवति एतादृशदोषरहिताः इमे नित्यनिरवध्याः ज्ञानादिगुणगणाः नित्यनिरवध्याः स्पष्टयति ज्ञानक्रियैश्वर्याद्यनन्तगुणगुणगुणगण अपरिमितदिव्यसूरयः शेषदैकरतिः अवध्यम् इत्याकारकं नास्ति निरतिशयज्ञानक्रियमेव ज्ञानं क्रिया एव ऐश्वर्यम् एतेषां तदपि स्पष्टयति येषां ज्ञानस्य निरतिशयत्वं परमात्मज्ञानतुल्यत्वं ज्ञानं निरतिशयं ज्ञानं सातिशयं ज्ञानं नास्ति निर्गतं निर्गतः अतिशयः यस्य ज्ञानस्य तज्ज्ञानं निरतिशयं ज्ञानम् अतिशयो भवति चेत् कश्चन सीमाविशेषो भवति सीमा एव नास्ति तादृशम् अपरिमितं ज्ञानं तत् नाम परमात्मज्ञानं नाम परमात्मज्ञानतुल्यस्तरे एव भवन्ति एते के नित्याः अतः परमात्मज्ञानतुल्यत्वं नाम परमात्मा यथा स्वप्रकाशः सर्वज्ञः तत्समानरूपेण एतेपि ज्ञाने दोषमेव न पश्यन्ति दोष एव न भवति तेषां तादृशं परमात्मज्ञानसमानं ज्ञानमेतेषाम् अतः परमात्मनि यथा दोषो न भवति तथा नित्येषु दोषो न भवति मुक्ताः अपि परमात्मज्ञानसमानाः भवन्ति परन्तु बद्धावस्थातः मोक्षावस्थां प्राप्य परमपुरुषसङ्गत्या तत्तादृशज्ञानातिशयः भवति परन्तु पूर्वं बद्धावस्थायां ज्ञानसङ्कोचादिकं निखिलमपि आसीत् अवध्यादिकं निखिलमपि आसीत् अतः नित्यनिरतिशयज्ञानाः परमपुरुषसदृशज्ञानाः तज्ज्ञाने परमात्मतुल्यत्वं निरतिशयज्ञानम् इत्युक्त्या ज्ञायते तादृशनिरतिशयज्ञानवन्तः इमे नित्याः नित्यसूरयः एवं क्रियापि निरतिशयक्रिया क्रियायाः निरतिशयत्वं स्वच्छन्दानन्तकैङ्कर्यात्मकत्वं क्रियायां निरतिशयत्वं कीदृशम् इति चेत्
स्वतन्त्ररूपेणैव स्वयमेव इच्छन् कैङ्कर्यादिकं करोति। एकं कैङ्कर्यमिति न, अनन्तं कैङ्कर्यम्। एकं कैङ्कर्यं तु यः यदर्थं नियुक्तः सोऽपि करोति, परन्तु एते नित्याः स्वतः एव यथा इच्छन्ति तथा स्वयमेव तत् कर्म तत्तत् स्वरूपेण तत्तत् कैङ्कर्यादिकं कर्तुं शक्नुवन्ति। मालास्वरूपेण भूत्वा मालाकैङ्कर्यान् कुर्वन्ति, मालाग्रथनस्वरूपेण भूत्वा मालाग्रथनं कुर्वन्ति, चामरग्राहिणो भूत्वा चामरसेवां कुर्वन्ति, स्वयमेव चामरस्वरूपोऽपि भूत्वा तत् चामरकैङ्कर्यं करोति। अन्यान्यस्वरूपेणैव स्वयमेव एकाकी विभिन्नं कैङ्कर्यादिकं कर्तुं प्रभवति। तत्र अस्मत्कृते दृष्टान्तः आदिशेषः। तत्र अस्मत्कृते दृष्टान्तस्वरूपाः पूर्वाचार्याः। सर्वेपि पूर्वाचार्याः विविधं कैङ्कर्यादिकम् एकाकिनः एव कुर्वन्तः आसन्। कस्यापि निरीक्षणं न कुर्वन्ति स्म, स्वतः एव कुर्वन्ति। अन्ये केचन आगच्छन्ति चेत् तेषां कृते अवकाशं यच्छन्ति। स्वयं तत् कैङ्कर्यं कर्तुं कदापि नीरसः न भवति। सर्वदा स्वच्छन्दरूपेणैव, स्वस्यैव इच्छा, स्वच्छन्दता इति चेत् स्वस्यैव इच्छा, स्वतन्त्रेच्छा, स्वतन्त्रेच्छया एव सततं विभिन्नं कैङ्कर्यादिकं, तदेव वदन्ति खलु मल्टिपल् डैमेन्शनल् आक्टिविटीस्। एवं रूपेण परमपुरुषस्य विभिन्नं कैङ्कर्यादिकं कर्तुं एते समर्थाः सन्तः आनन्देन तत् कुर्वन्ति। अतः क्रियायां निरतिशयत्वं कीदृशम् इति चेत् स्वच्छन्द अनन्तकैङ्कर्यात्मकत्वमेव क्रियायां निरतिशयत्वं। निरतिशयक्रियावन्तः, निरतिशयज्ञानिनः के नित्यसूरयः। निरतिशयं ज्ञानं, निरतिशयं कैङ्कर्यं, क्रिया, तदेव तेषाम् ऐश्वर्यम्। तादृश निरतिशय ज्ञानक्रियैश्वर्यादिगुणः। ऐश्वर्यस्य निरतिशयत्वं परमात्मकैङ्कर्योपयोगि स्वेच्छागृहीत शरीरेन्द्रियादिनियमने निर्विघातत्वम्। तत्र ऐश्वर्यस्यापि निरतिशयत्वं पुनः दर्शयन्ति। निरतिशयक्रिया, निरतिशयज्ञानं, निरतिशय ऐश्वर्यम्। स्वेच्छया एव परमपुरुषस्य कैङ्कर्यार्थं शरीरम्, इन्द्रियं, निखिलमपि योजयति। तत्र कैङ्कर्योपयोगित्वेन रूपेण स्वेच्छागृहीतशरीरादिकम् भगवान् आदिशति, नियमयति इति कृत्वा सः विभिन्नं शरीरादिकं वा इन्द्रियादिकं वा परमपुरुषे योजयति इति न। स्वेच्छागृहीत। ओ परमपुरुषस्य कृते मया व्यजनसेवा कार्या इति व्यजनरूपेण भूत्वा तत्र गच्छति। मया चामरसेवा कार्या, अतः चामररूपेण भूत्वा अत्र चामरसेवां करोति। चामरग्राही भूत्वापि करोति। मया चन्दनानुलेपनं कर्तव्यम्, अतः तदर्थं
स्वां स्वेच्छया एव शरीरेन्द्रियैः सह तस्मिन् कैङ्कर्ये समाविष्टं करोति। अतः तादृशेषु कार्येषु शरीरम् इन्द्रियम् इत्यादीनां नियोजने कदापि क्षतिः न भवति, विघातः न भवति। वयम् अत्र अस्मिन् लोके बद्धलोके विभिन्नेषु कैङ्कर्येषु अस्माकं शरीरम् इन्द्रियम् इत्यादिकं योजयामः तर्हि विघातः भवति, श्रान्तो भवामः, कदाचित् व्याध्यादयोपि आयान्ति। अनवरतं परमपुरुषस्य मन्दिरस्य सन्निधावेव तिष्ठति तर्हि पादवेदनादिकं सर्वं समागच्छति। ये परं नित्यसूरयः तेषां कृते तादृशशरीरादिषु इन्द्रियादिषु विघातादिकं व्याध्यादिकं क्लेशादिकं दुःखादिकं किमपि न भवति। तथा तान् योजयन्ति एते। यतोहि एतेषां शरीरमपि नित्यं शरीरम्, इन्द्रियादिकमपि नित्यम्। अप्रच्युतरूपेण तं शरीरम् इन्द्रियं निखिलमपि परमपुरुषकैङ्कर्ये सार्वकालिकरूपेण भिन्नभिन्नरूपेणापि योजयन्ति, तथापि शरीरे इन्द्रिये कुत्रापि विघातो न भवति। तादृश निर्विघातत्वमेव ऐश्वर्यम्। वयं वदामः खलु कदाचित् परमपुरुषेण भवत्कृते एतादृशं योग्यं शरीरम् इन्द्रियादिकम् अनुगृहीतं येन सार्वकालिकरूपेण भगवत्कैङ्कर्यं कर्तुम् अर्हति, तत्तादृशं सौभाग्यं एतस्मिन् बद्धलोके यद् सर्वेषां कृते तु न उपलभते। उपलभ्यते चेदपि सामयिकरूपेण किञ्चित् कालावधि, उपदशवर्षपर्यन्तं वा उपविंशतिवर्षपर्यन्तं वा 40 वा कैङ्कर्यादिकं कर्तुं शक्नुवन्ति। तदपि नियमितरूपेण। अनियतरूपेण सेवादिकं सततं कर्तुं न पारयन्ति। सततं कर्तुं गच्छन्ति चेत् व्याध्यादिना पीडिताः भवन्ति, वेदनादिना आच्छन्नाः भवन्ति, विघातादिकं सम्भवति। परन्तु नित्यानां कृते कदापि विघातादिकं शरीरेन्द्रियादिषु न सम्भवत्येव, तदेव ऐश्वर्यं तेषाम्। अनवरतकैङ्कर्यकरणेपि शरीरेन्द्रियादिषु निर्विघातत्वरूपमेव ऐश्वर्यम्। न तु सर्वविषयत्वम्। सर्वेषु विषयेषु अन्वयः एतस्यैव विभिन्नेषु इत्येतदेव इति तु न। तत्तु पूर्वमेव उक्तं। नित्यरूपेणैव सर्वं एषः करोति इत्यनेन। सर्वविषयत्वं किमर्थं न इति चेत् यथा परमपुरुषः सर्वं करोति तत्सर्वं एषः करोति इति तु न। नित्यक्रिया इति चेत् भगवान् जगत् सृष्टिं करोति तदपि करोति वा, कर्तुं शक्नोति वा एषः इति चेत् न। तद्विना परमपुरुष आज्ञया परमपुरुषस्य सङ्कल्पेन निखिलमपि कार्यं कर्तुं प्रभवति। कदाचित् परमपुरुषस्य सङ्कल्पेन नित्याः अपि भुवितले अवतरन्ति परमपुरुषेण सह। अत एव खलु वयं वदामः अयम् अनन्तस्य अवतारः, अयं विश्वक्सेनस्य अवतारः, अयं षठकोपदिव्यसूरेः अवतारः इत्यादि अपि वदामः। अयं वैनतेयस्यैव अवतारः इत्यपि वदामः। अयम् आञ्जनेयस्य स्वरूपरूपेण विद्यमानः इति वदामः। आञ्जनेयस्तु चिरञ्जीवी अत्रैव वर्तते। चिरञ्जीवी सन् सः मुक्तः, नित्यमुक्तः।
स्वसंकल्पेन परमपुरुषस्य संकल्पेन एते संसारमण्डले अपि अवतारादिकं प्राप्य कैङ्कर्यादिकं कर्तुं शक्नुवन्ति, परन्तु जगत् सृष्ट्यादिकं कर्तुं न शक्नुवन्ति। तद्विना अन्यत्र सर्वत्रापि एतेषां कृते परमपुरुषसङ्कल्पेन सर्वत्रापि अवस्थानम्। एवं भवन्ति एते नित्यसूरयः। यतोहि भगवद्विपरीतं कर्तुमेव न पारयन्ति, अतः तदनुकूलाः एव इमे, सर्वथा अनुकूलाः। तदनुकूलक्रियाकारित्वमेव भवति, तद्विपरीतं तु सर्वथा न भवति। अत एव एते नित्यमुक्ताः। अतः स्पष्टयति अत्र सर्वविषयक्रिया इति तु नास्ति। किमर्थमिति चेत् जगद्व्यापारवर्जम् इति सूत्रमस्ति, पश्यन्तु। जगद्व्यापारवर्जं प्रकरणात् असन्निहितत्वाच्च इति न्यायात्। अस्य क्रियाकारित्वं कीदृशं नित्यमुक्तस्य इति चेत् सर्वं भवति, परन्तु जगद्व्यापारवर्जं। तत् कथं ज्ञायते? प्रकरणात् ज्ञायते। तत् जगद्व्यापारः जगत्सृष्टिस्थितिलयादिकं तत्कृते विनियुक्तमपि नास्ति नित्यमुक्तानां। तत्तु जगत्सृष्टिस्थित्यादिकं परमपुरुषस्य एकस्यैव तस्यैव कार्यं। तत् सः यं यदर्थं नियमयति सः तत् कर्तुं प्रभवति। पितृरूपेण मनुष्यशरीररूपेण विद्यमानानां केषाञ्चित् सर्जनार्थं पिता नियुक्तः, अतः सः तत् करोति। चतुर्मुखब्रह्मारूपेण जगत्सृष्ट्यर्थं नियुक्तः, अतः सः करोति। भगवता एव अभिव्यञ्जितः सः चतुर्मुखः। तदभिव्यञ्जितः एव श्रीरुद्रः, योऽयं लयकया कार्यार्थं नियमितः। अतः भगवत्सङ्कल्पेन भगवन्नियमनेन तल्लयकार्यं सः करोति, सृष्टिकार्यं एषः करोति। स्वयमेव विष्णुः व्यापकरूपेण बहुभूत्वा सर्वत्र व्याप्य वितिष्ठन् जगद्रक्षाकार्यं करोति। अतः जगद्व्यापारवर्जं प्रकरणादसन्निहितत्वाच्च इति न्यायात् सर्वविषयक्रियाकारित्वं मुक्तानाम् इति न मन्तव्यम्। मुक्ताः सर्वं कर्तुं प्रभवन्ति परमपुरुषसङ्कल्पेन जगद्सृष्टिस्थित्यादिकं विहाय। यतोहि परमपुरुषस्य अनुकूलाः इमे, अतः सृष्टिस्थित्यादिकं एते कर्तुमेव न गच्छन्ति। यत्र आज्ञासङ्कल्पः परमपुरुषस्य तत्रैव इमे प्रवृत्ताः भवन्ति, तदेव एतेषां स्वरूपमपि। अतः स्वकीयं स्वरूपं यद्वर्तते तदपहाय एते प्रवृत्ताः न भवन्ति। अत्र निरतिशयज्ञानक्रियैश्वर्यादिः अनन्तो गुणगणः येषामिति विग्रहः। निरतिशयज्ञानक्रियादि गुणगणाः ये अपरिमित उदारगुणसागराः नित्यसूरयः। अपरिमित नित्यसूरिभिः अपरिमिताः असङ्ख्याः, एतेषां परिमितिर्नास्ति। इयन्तः एव इति न। एवं एते अनन्तगुणगणाः। कैः इति चेत्
ज्ञानं क्रिया ऐश्वर्यम् इत्यादि अनन्तैः गुणैः परिपूर्णाः इमे नित्यसूरयः अनन्तगरुडविश्वक्सेनादयः तैः अनवरत अभिष्टुतचरणयुगलः। अतः तत्र विग्रहं दर्शयति। अनन्तः गुणगणः येषां ते अनन्तगुणगणाः नित्यसूरयः तैः सूरिभिः ते च अपरिमिताः असङ्ख्येयाः सूरयः। अतः अपरिमित असङ्ख्येयसूरिभिः। अपरिमिताः सूरयः इति चेत् किमर्थः? परिमितिर्नास्ति, संख्या परिमितिर्नास्ति, असङ्ख्येयाः इत्यर्थः। ते सदा पश्यन्ति सूरयः तद्विप्रासो विपन्यवो जागृवागुं सस्समिन्धते इति यत् वेदवाक्यं तत् अत्र अनुसन्धेयम्। अतः तस् इत्यनुसन्धानेन आह अनवरत अभिष्टुतचरणयुगलः। सदा पश्यन्ति, पश्यन्तः सन्तः जागृवागं सः समिन्धते। सर्वदा जागृताः एव परमपुरुषस्य स्तुतिं कुर्वन्ति। विपन्यवः तस्य व्याख्यानं कृत्वा दर्शयन्ति वेङ्कटनाथवर्याः श्रीमद्वेदान्तदेशिकाः। विपन्यवः विशेषेण स्तुतिशीलाः। पन्यवः इति चेत् परमपुरुषस्य स्तुतिः येषां शीलं स्वभावः। परमपुरुषस्य स्तुतिरेव स्वभावः येषां ते सूरयः। स्वभावे एव स्तुतिः आयाति, नाम सर्वदा परमपुरुषमेव स्तुवन्ति इत्यर्थः। अष्टाक्षर द्वादशाक्षर इत्यादि विभिन्न मंत्र पुरस्चरणरताः स्तुतिशीलाः। विपन्यवः पन धातुः तत्र पन इत्यस्य पण धातुः पण स्तुतौ व्यवहारे च इत्यस्ति। अतएव व्यवहारार्थः यथा आयाति तदानीं विपणिः इत्यायाति। विपणिः नाम व्यवहारस्थानं। विपणिः पण्यवीथिका मार्केट् विपणिः इति चेत् तत्र व्यवहारार्थधातुः सः व्यवहारार्थकः पण धातुः। पण धातुः अर्थद्वये वर्तते। एकः व्यवहारः अर्थः, द्वितीयः स्तुतिः अर्थः। अत्र स्तुत्यर्थे वर्तते पण धातुः। नकारः नकारं प्राप्नोति, विपणिः इति भवति। विपणं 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 विशेषेण स्तुतिः येषां स्वभावः ते विपन्यवः। व्यवहारे स्तुतौ च पण धातुः अथवा पन च इति धातुपाठः। पण अथवा पन किमपि धातुं स्वीकृत्य वक्तुं शक्यते। अनवरत अभिष्टुत विपन्यवः विपण्यवः यत् अनवरत अभिष्टुतचरणयुगलः इत्युक्तं खलु तस्य कृते अनवरत अभिष्टुतिः अभितः स्तुतिः अभिष्टुतेत्यभिर्विशब्दः अभिष्टुतेति अभिष्टुतः इत्यत्र अभिः इत्यस्ति। अभितः तस्य परितः इत्यर्थः। तदेव विशेषेण स्तुतिः चेत् परितः स्तुतिः। परमपुरुषं यत्र पश्यन्ति तदा स्तुतिं कुर्वन्ति, यदा पश्यन्ति तदा स्तुतिः।
सर्वदा पश्यन्ति यतः सर्वदा स्तुति सर्वदा मंत्रादिना स्तुतिं कुर्वन्तः इमे यदा च परमपुरुषं साक्षात् पश्यन्ति तदानीम् आम्नायादिना तं स्तुवन्तः एव भवन्ति इत्यभिप्रायः। स्तुतिशीलत्वात् अनवरतत्वोक्तिः अनवरत अभिष्टुतचरणयुगलः इत्युक्तं खलु। स्तुतिः येषां शीलं स्वभावः भवति चेत् तदानीं निरन्तररूपेण भवति। तदेव अनवरत इति शब्देन तत्र प्रोक्तम्। एतादृशाः इमे दिव्यसूरयः तैः सर्वदा अभिष्टुतचरणयुगलः सः परमपुरुषः पुरुषोत्तमो नारायणः। सः पार्थं रथिनम् आत्मानं सारथिं च सर्वलोकसाक्षिकं चकार। वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः इति अग्रिमं विशेषम्। स्तुतिर्भवति चेत् तस्य सम्पूर्णस्य स्तुतिर्भवति इति चेत् वक्तुं शक्यते इत्यर्थः इति खलु। यद्यत् यावत् स्तुतिः क्रियते तावता अपि तस्य गुणगणानां स्वरूपाणां वा उपवर्णने शब्दः एव पूर्णो न भवति। शब्दः मन अनुसारी मनः अनुसृत्यैव खलु शब्दः भवति। मनः यच्चिन्तयति तदेव खलु वागिन्द्रियम् उपवर्णयति। मन एव परावृत्तिं प्राप्नोति। इतः परं तम् अहं मननं कर्तुं न प्रभवामि तावदधिकं यावद् गच्छामि तावदस्ति। मनसापि तदीयं स्वरूपं रूपं गुणः विभवः इत्यादयः इयत् इत्येवं रूपेण परिच्छिद्य एतावत् इत्येवं रूपेण विविच्य चिन्तयितुमपि न शक्नोति। अतः तदीयस्वरूपस्वभावादिकं निखिलमपि वागतीतं मनोतीतं च वाङ्मनस अपरिच्छेद्यं वाचा मनसा च परिच्छिद्य एतावत् इत्येवं रूपेण परिच्छिद्य उपवर्णने असमर्थम्। अतः अपरिच्छेद्यत्वमेव स्वभावः अपरिच्छिन्नत्वमेव स्वभावः। एवं रूपेण विद्यमानः सः परमपुरुषः पुरुषोत्तमो नारायणः। भक्तियोगमवतारयामास। स्तुतिविषयत्वप्रसक्तमैश्वर्यादेः इयत्ता रूपं परिच्छेदकमपाकरोति। स्तुतिविषयो भवति चेत् तदानीं वागतीतः न मन अतीतः न इति स्यात् खलु। अतः तदीयं स्वरूपं स्वभावम् ऐश्वर्यं क्रिया निखिलमपि इयत्तारूपं परिच्छेदम् अपाकरोति दूरीकरोति। यत् इत्येवं रूपेण परिच्छेदो नास्ति। वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः। अतः श्रुतौ भणितं खलु यस्यामतं तस्य मतं मतं यस्य न वेद सः।
अहं परमपुरुषस्य स्वरूपं स्वभावादिकं गुणगणादिकं जानामि इति चेत् सः न जानाति इत्यर्थः। यतोहि पूर्णं ज्ञातुं न शक्नोति। कुतः? वाङ्मनसा परिच्छेद्यः। वाङ्मनसा परिच्छेद्यत्वादेव हेतोः यस्य मतं तस्य मतं मतं यस्य न वेद सः। तस्यैव अर्थस्य अनुसन्धानं पुनरपि तत्र पञ्चस्तुतौ स्तबके आयति। मतम् अमतं मतं मतमतामतं स्तुतं परिनिन्दितं भवति निन्दितं स्तुतम्। इति वदराजम्। one second. एतेन ऐपवन्त यस्या मतं तस्य मतं मतं यस्य न वेदसः अविज्ञातं विजानतां विज्ञातमविजानतां सो अङ्गभेद यदि वा न वेद। ऋग्वेदीयं वचनम् अस्माकं मुदुक्षान्तिमन्त्रमध्येपि आगच्छति। सो अङ्गवेद यदि वा न वेद। सः अङ्ग परमपुरुषस्य अङ्ग नाम तिष्ठतु। वेद इति चेत् सः न वेद इत्यर्थः। यः न वेद इति वदति सः वेद जानाति इत्यर्थः। किं जानाति? न वेद इति जानाति। वेत्तुं न शक्नोति इत्याकारकम् अंशं यः जानाति सः जानाति। इयत्ता परिमितिर्नास्ति। अतः वाचा वक्तुं न शक्नोति इत्याकारकं तत्त्वं यः जानाति सः परमपुरुषतत्त्वं जानाति इत्यर्थः। तदेव अविज्ञातं विजानतां विज्ञातमविजानताम्। अन्यत्र उक्तं यतो वाचो निवर्तन्ते वाङ्मनसा परिच्छेद्यः वागपरिच्छेद्यस्वरूपस्वभावः वाचो निवर्तन्ते। अग्रे उक्तम् अप्राप्य मनसा सह। मनसा सह अतिवर्तते। सः प्राप्तः एव न भवति। प्राप्त इव भाति परन्तु प्राप्तो न भवति। यतोहि ततोप्यग्रे अस्ति। मनः यावद् गच्छति ततोप्यग्रेऽपि तस्य विद्यमानत्वात् मनसा यदवाप्तं तदेव इदं परं ब्रह्म परमात्मतत्त्वम् इति न अवगन्तुं शक्नोति। वयं शास्त्रज्ञानादिना यावदवगच्छामः तावदेव परं ब्रह्मतत्त्वम् इत्यपि वक्तुं न शक्नुमः। यतोहि ततोप्यग्रे अस्ति परं ब्रह्मतत्त्वं। तदन्ये केचन इतोप्यग्रे प्रतिभाशालिनः गन्तुं शक्नुयुः। ये गन्तुं शक्नुयुः ते गच्छन्ति ततोप्यग्रे अस्ति परमपुरुषः। नाम बुद्ध्यतीतः। बुद्ध्यतीतः इत्यस्य बुद्धिमतिक्रान्तः इत्यर्थः। तमपि अतिक्रम्य वर्तते। तस्य बुद्धेः परिमितौ इयदेव इति निर्वक्तुं विचिन्तयितुं सः शक्तः न भवति। अतः वाङ्मनसयोः अवेद्यत्वार्थतां वदन्तोः निरस्ताः। वाङ्मनसा अगोचरमिति चेत् वाचा न वक्तुं शक्नोति, मनसा न वेत्तुं शक्नोति। अतः परमपुरुषः अवेद्यः इति वदन्ति चेत् न, परमपुरुषः अवेद्यः न, इयदेव इति वेद्यो न इत्यर्थः।
कुतः परमपुरुषः अपरिच्छिन्नः अतः यः अपरिच्छिन्नत्वेन रूपेण परमपुरुषस्वरूपं वेत्ति सः परमपुरुषं वेत्ति यः मनो अपरिच्छिन्नत्वेन रूपेण वागपरिच्छिन्नत्वेन रूपेण परमपुरुषस्य स्वरूपं वेत्ति इदम् अपरिच्छिन्नम् इयत्ता परिमितं न इति यः वेत्ति सः वेत्ति। अन्यथा अमतं मतं मतमतामतम् इति वक्तुं न शक्यते। यस्य अमतं तस्य मतं मतं यस्य न वेदसः यस्य अमतं तस्य मतमिति वदति। यः अवेद्यम् इत्येवं रूपेण वेत्ति नाम इयत्ता परिमितरूपेण वेत्तुं शक्यं न इति यः वेत्ति सः वेत्ति। अतः परमपुरुषस्वरूपम् अवेद्यम् मनो अगोचरम् इति न तत्स्वरूपम् इयत्ता परिमित्यागोचरं न इत्येव अभिप्रायः। अतः ये परम् अवेद्यत्वमेव वर्णयन्ति तेषां मतं पूर्णरूपेण निरस्तम्। ते निरस्ताः कुतः श्रुतिवाक्यानुगुणम् अस्य व्याख्यानं कर्तव्यं खलु। अन्यथा परमपुरुषं जानीहि इति श्रुतिरेव वक्ति। यद् अवैद्यं तद् विजिज्ञासस्व इति किमर्थं वक्ति? तत् परं ब्रह्म विजिज्ञासस्व जिज्ञासां करोतु तदानीं तद् ब्रह्म ज्ञातं भवति त्वत्कृते इति शिष्यं श्रुतिः चोदयति प्रेरयति। परमपुरुषस्य वेदनार्थं सः प्रवृत्तो भवेत् तथा करोति। यदि अवेद्यं तर्हि विजिज्ञासस्व इति कथमुच्येत श्रुतिः? परन्तु वक्ति तं विजिज्ञासस्व। यद् जिज्ञासां कृत्वा जानाति तदेव ब्रह्म। तद्विजिज्ञासस्व तद्ब्रह्म इति खलु वक्ति। अन्यत्र इदं परं ब्रह्म मनसा तु विशुद्धेन ज्ञातुं शक्यं। यदि अवेद्यं तर्हि मनसा तु विशुद्धेनैव परं ब्रह्म ज्ञातं भवति इति कथम् उच्येत? यदि परं ब्रह्म अवेद्यं तर्हि ब्रह्मवित् इत्येव न स्यात् कोऽपि। सः ब्रह्मविद् भवति। ब्रह्मवित् कः? कुतः? ब्रह्म अवेद्यमेव न खलु। अतः वाङ्मनसा अपरिच्छेद्यम् इत्यस्य वाग् अवेद्यं मनो अवेद्यम् इत्येवं रूपेण वाग् वाचा वक्तुं शक्यं न एवञ्च वेत्तुं शक्यं न अवेद्यम् इत्येवं रूपेण न वक्तव्यम्। अवेद्यं चेत् ब्रह्मवित् इति कः सिद्धो भवति? आनन्दं ब्रह्मणो विद्वान्। परमपुरुषस्य तस्य आनन्दस्वरूपं परमानन्दस्वरूपं यः वेत्ति सः विद्वान्। तस्य आनन्दस्वरूपं जानाति चेत् अवगच्छति चेत् अनुभुङ्क्ते चेत् तदानीं सः ब्रह्मवित् इत्यादिभिः यतो वाचो निवर्तन्ते इत्यत्र यच्छब्दादिभिश्च विरोधप्रसङ्गः। यतो वाचो निवर्तन्ते अप्राप्य मनसा सह वाचः निवर्तन्ते यतः इत्यस्ति। यस्मात् कारणात् वाचः निवर्तन्ते। परमपुरुषस्य तादृश निरतिशय स्वरूप स्वभावादिकम् अपरिच्छिन्न रूपेण विद्यमानं
अवगत्य वाक् निवर्तते नाम प्रतिनिवृत्तो भवति वाक् प्रयोगमपि कर्तुं न शक्नोति तावदाश्चर्यम् अनुभुङ्क्ते अब्बब्बा एतावत् स्वरूपं वा तस्य परमपुरुषस्य एतावत् गुणगणमण्डितत्वं वा एतावत् ऐश्वर्यविशिष्टत्वं वा इति यस्य कस्यापि सामान्यरूपेण जीवलोके विद्यमानस्य बद्धस्य कस्यचित् श्रीमद् पुरुषस्य सविधे विद्यमानम् ऐश्वर्यं सहस्र कोटि रूप्यकादिकं धनकनकादिकं सर्वम् एकस्मिन् गृहे वा आङ्गणे वा प्राङ्गणे वा पश्यामः तदानीमेव वयम् आश्चर्यचकिताः भवामः अब्बब्बा एतावदैश्वर्यं वा एकस्य सविधे इति वागेव न प्रवृत्तो भवति तत्रैव इति चेत् परमपुरुषस्य ऐश्वर्यम् इति चेत् अण्डकोटिब्रह्माण्डनायकः सः त्रिपाद्विभूतिः एकवाद्विभूतिः आहत्य चतुष्पाद्विभूतिः तावदैश्वर्यम् इति चेत् तत् परिमितं न अपरिमितं तदानीं वाक् न प्रवर्तते यतो वाचो निवर्तन्ते वाचो निवर्तन्ते इति तावदेव नोक्तं यतः वाचो निवर्तन्ते इत्युक्तं यस्मात् कारणात् वाचः निवर्तन्ते यस्मात् कारणात् इति चेत् अपरिमित ऐश्वर्यकारणात् वाचः निवर्तन्ते वेद्यमेव न तत् परं ब्रह्म तर्हि तस्मात् वाग् निवर्तते इति कथं वक्तुं शक्यते अतः तत्र वाचो निवर्तन्ते अप्राप्य मनसा सह इत्यत्र वाचा वक्तुं न प्रभवति यतोहि वेद्यो न इत्यभिप्रायेण प्रयुक्तं नास्ति अन्यथा यच्छब्दः निरर्थकः स्यात् यतो वाचो निवर्तन्ते इत्यत्र अतः यच्छब्दादिभिश्च विरोधप्रसङ्गः तादृशविरोधप्रसङ्गपरिहाराय अस्माभिः मुख्यरूपेण तत् आलोकनीयं विरोधपरिहाराय मुख्यमूर्तिनिषेधविषयतया व्यवस्थाप्यत इति चेत् विरोधपरिहारार्थमेव मुख्यवृत्तिः निरस्यते नाम अवेद्यम् इत्येवं रूपेण उच्यते चेत् आगतोऽसि मत्पन्थानं विषयव्यवस्था तु यथा प्रमाणमस्माभिः क्रियते इति विशेषः यथा प्रमाणमेव खलु वयमपि विषयव्यवस्थां कुर्मः प्रमाणवचनमस्ति तद्विजिज्ञासस्व मनसा तु विशुद्धेन ब्रह्मवान् भवति ब्रह्मविद् भवति ब्रह्मवेद ब्रह्मवित् आनन्दं विद्वान् ब्रह्मणो विद्वान् प्रमाणानुगुणमेव सर्वेषां वाक्यानाम् अर्थपरिकल्पनं कर्तव्यम् अर्थानुसन्धानं कर्तव्यम् अतः वाङ्मनसेत्यादिकं परमव्योमविशेषणतया केचिद् व्याचक्षते वाङ्मनसा परिच्छेद्यं किं यत् परमव्योम वाङ्मनसा परिच्छेद्य परमव्योमनिलयः इति व्योमविशेषणरूपेण वैकुण्ठगद्यादिषु उक्तं खलु अतः वाङ्मनसा परिच्छेद्यत्वं तत्रोच्यते इत्येवं रूपेण वदन्ति तत्र नास्ति इति न वदामः वैकुण्ठगद्यादिषु वर्तते परन्तु परमपुरुषेऽपि वाङ्मनसा परिच्छेद्यत्वम् अन्वितं भवति इति दर्शयितुमेव अत्र
वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः परमपुरुषः नारायणः इति। वयन्तु अत्रैव षष्ठाध्याये योगिनामपि इति श्लोके वाङ्मनसा परिच्छेद्य स्वभावम् इति परमात्मविशेषणत्वेनैव अभिधानात् कुमति निरासार्थम् अपेक्षितत्वाच्च अत्रापि तथा विवक्षामाचक्ष्महे। योगिनामप्येषाम् अत्रैव षष्ठाध्याये श्लोकः। तत्र योगिनां कृते तत् परमपुरुषस्य अपरिच्छेद्यस्वरूपत्वमपि अवगमनयोग्यम् इत्येवं रूपेण उच्यते। नाम ये परं योगिनः परमपुरुषयोगे वर्तन्ते ते एव परमपुरुषस्य अपरिच्छेद्यत्वम् अपरिमितत्वं वाङ्मनसा अगोचरत्वम् इत्याकारकम् अवगन्तुं शक्नुवन्ति इत्यर्थे उपपादनं कुर्वन्ति। तदानीं वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः सः परमपुरुषः इति परमपुरुषविशेषणत्वेनैव रूपेण उपपादनं कृतं। परमव्योमविशेषणरूपेणैव भवितव्यमिति तु न, परमपुरुषविशेषणरूपेणापि तत् उपपादितं। वाङ्मनसा परिच्छेद्य स्वरूपस्वभावं परमात्मानं परमपुरुषं योगिनः अवगच्छन्ति इति योगिनामपि इत्याकारकश्लोकव्याख्यानावसरे उक्तम्। अतः तदनुगुणत्वेन रूपेण अत्रैव परमपुरुषविशेषणत्वेनैव रूपेणैव वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः पुरुषोत्तमः नारायणः भक्तियोगम् अवतारयामास। अतः वाङ्मनसा परिच्छेद्यत्वं केवलं परमव्योमविशेषणरूपम् इत्येवं रूपेण व्याख्यानं कृत्वा अवेद्यत्वं परमपुरुषस्य उपपादनार्थं प्रवृत्तिः अन्यमतस्कैः क्रियते, तत् अस्माभिः नाङ्गीक्रियते। अत एव अत्रैव वयं विचारम् एतादृशीं विवक्षाम् आचक्ष्महे इति दर्शयन्ति। कुमति निरासार्थम् अपेक्षितत्वात् आचक्ष्महे, अत्रापि आचक्ष्महे। इदं विशेषणं परमपुरुषस्य विशेषणम् इत्येव अत्रापि आचक्ष्महे। परमव्योमविशेषणमेव इति न, सत्यं परमव्योमविशेषणत्वेन रूपेण भगवद्रामानुजार्यैः एव अन्यत्र वैकुण्ठगद्ये उपपादितं। परमव्योम अपि वाङ्मनसा परिच्छेद्यमेव। यथा परमव्योम वाङ्मनसा परिच्छेद्यं तथा परमव्योमनिलयः परमपुरुषः सः श्रीमन्नारायणः अपि वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः। अतः अत्र परमपुरुषविशेषणत्वेन रूपेणैव उपपादितम्। तदग्रे स्वोचितविविधविचित्र इत्यादि अग्रिमं विशेषणं तत् कथमिति अग्रिमे वर्गे आलोकयामः। तद्विशेषणं तावत् एवमस्ति। अद्यतनं विशेषणं यदालोकितं तत् स्वसङ्कल्पानुविधाय स्वरूपस्थितिप्रवृत्तिभेदाशेषशेषतैकरतिरूपनित्यनिरवध्यतिशयज्ञानक्रियैश्वर्याद्यनन्तगुणगणापरिमितसूरिभिरनभिः अनवरताभिष्टुतचरणयुगलः वाङ्मनसा परिच्छेद्य स्वरूपस्वभावः। तदग्रे परमव्योमनिलयो अस्ति खलु, तदपि उपपादि। सः परमपुरुषः परमव्योमनिलयः स्वोचितविधविचित्रानन्तभोग्यभोगोपकरणभोगस्थानसमृद्धानन्ताश्चर्यानन्तमहाविभव अनन्तपरिमाणनित्यनिरवध्य अक्षरपरमव्योमनिलयः। परमव्योम तस्य निलयः भवति, गृहं भवति, ओकः आश्रयस्थानं परमपदं तत्।
तस्य किम् अपरं नाम अक्षरम् इति नाम परमव्योम वैकुण्ठः न क्षरति क्षीणं न भवति नष्टं न भवति नाम सः लोकः अपि नित्यः अयं लोकः कर्मलोकः अंडकोटिब्रह्माण्डः सः अनित्यः लोकः सः लोकः परमव्योमलोकः वैकुण्ठलोकः सः अक्षरलोकः क्षरं न क्षरो न भवति नित्यलोकः इत्यर्थः नित्यलोकनिलयः परमपुरुषः सत्यं खलु नित्यशरीरः नित्यविग्रहः नित्यस्वरूपरूपगुणविभवादिविशिष्टः नित्यरूपेणैव अनवरतैः विभिन्नैः नित्यसूरिभिः स्तूयमानः यत् तत्कृते विद्यमानः लोकः अपि नित्यरूपेण भवेदेव खलु आश्रयस्थानं यस्मिन् लोके तस्य अनवरत अभिष्ठुत्यादिकं चलति सः लोकः अपि नित्यः अक्षरलोकः तस्य व्योम इति नाम व्योम इति चेत् आकाशम् अयम् आकाशस्तु भौतिक आकाशः एष तु लोकः परमव्योमः नाम श्रेष्ठ आकाशः नित्यत्वादेव श्रेष्ठम् अपरिमितत्वादेव श्रेष्ठः अयं भूताकाशः अपि नष्टो भवति आकाशम् आत्मनि लीयते आकाशादात्मा आत्मन आकाशसम्भूतः आकाशाद्वायुः इत्येव खलु सृष्टिः लयोऽपि भवति चेत् इदम् आकाशम् आत्मनि लीयते परन्तु एषः आकाशः व्योमशब्देन उच्यमानः परमव्योम श्रेष्ठव्योम क्षयो न भवति अतः श्रेष्ठः नित्यरूपेण भवति अतः श्रेष्ठः अपरिच्छिन्नरूपेण भवति अतः श्रेष्ठः त्रिपाद्विभूतिरूपेण विस्ताररूपेण वर्तते अतः श्रेष्ठः अतः परमः तादृश परमव्योम एव निलयः निलयं गृहं यस्य सः परमव्योमनिलयः पुरुषोत्तमो नारायणः इति अग्रिमं विशेषणं व्याख्याय श्रीमद्वेदान्तदेशिकाः वेङ्कटनाथवर्याः तात्पर्यचन्द्रिकायां व्याख्यानपुरस्सरम् अर्थानुसन्धानं कारयन्ति तत् कथमिति अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः।